गुरु ब्रह्मा गुरु विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। यः 20 श्लोकाः सम्पूर्णाः तावत्पर्यन्तं जातं भवतु। तत्र ह्यः किमुक्तम् इत्युक्तौ हम्म, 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 ह्यः एतावत्पर्यन्तं जातं आ, कार्यक नाम हेतुफलयोः शरीर धर्माधर्मयोः आ, इतरेतरोत्पत्तिर्वर्तते तच्च अयुक्तम्। आ, यतः पूर्वसिद्धत्वं कारणस्य अपेक्षते किन्तु यत् कारणत्वेन अभिमतं धर्माधर्मादिकं तत्तु शरीरजन्यम् एवञ्च शरीरं तज्जन्यत्वेन इष्यते इति परस्परजन्यता स्वीकारात् क्लेशः न युज्यते। बीजाङ्कुरन्यायोऽपि अत्र न युज्यते, सः साध्यसम एव भवति। एवञ्च अन्ततो गत्वा बुधैः अजातिरेव ख्यापिता इत्युक्तम्। अजातिरेव प्रदीपिता अजन्मैव सर्वेषाम्। भवतु तत्रैव इतोपि उच्यते कथं बुधैः अजातिः परिदीपिता इत्याह यदेतत् हेतु किमस्ति पूर्वापरपरिज्ञानम् पूर्वापरापरिज्ञानम् अजाते परिदीपकं जायमानाद्य वै धर्मात् कथं पूर्वं न गृह्यते इति। हम्म। यदेतत् हेतुफलयोः पूर्वापर अपरिज्ञानं तच्चैतत् अजाते परिदीपकं बोधकम् इत्यर्थः। बुधैः परिदीप्यते इत्युक्तं खलु बुधजनाः बोधयन्ति इति। कथं बोधयन्ति तत्र युक्तिः का इत्युक्तौ पूर्वापर अपरिज्ञानमेव अजाते परिदीपकम्। हम्म। इदानीं किं पूर्वं किम् अपरम्? देहः पूर्वो वा देहः पूर्वः धर्माधर्मादिकं तदनन्तरं तज्जन्यं वा अथवा धर्मा धर्माधर्मादिकमेव पूर्वं तदनन्तरं तज्जन्यं देहः इति वा इति निर्णयः कर्तुं न शक्यते। पूर्वापर अपरिज्ञानम् अजातेः परिदीपकम्। जायमानो हि च धर्मः गृह्यते। कथं तस्मात् पूर्वं कारणं न गृह्यते? देहो वा धर्मो वा जायते इति तु गृह्यते। ततः पूर्वं यदस्ति तत् कुतो न गृह्यते? कथं कुतो न ज्ञातु कुतः निर्णयः कर्तुं न शक्यते? अवश्यं हि जायमानस्य आम्, अवश्यं हि जायमानस्य ग्रहीत्रा तज्जनकं ग्रहीतव्यम्। जायमानं गृह्णाति किन्तु तज्जनकं तु न गृह्णाति इति तु अयुक्तं खलु, सम्यक् न भाति। हम्म। जन्यजनकयोः सम्बन्धस्य अनपेतत्वात्। हम्म।
तस्मात् अजादिपरिदीपकं तत्। सम्यक् अवगतं खलु? अत्र पूर्वोक्तमेव इतोपि विस्पष्टं वदन्ति। अ, अ, पूर्व नाम कार्यात् पूर्वं यद्वर्तते तदिदमेव इति ज्ञातुम् अशक्यत्वात् अत्र अजातिरेव वक्तव्यं सर्वेषाम् इति। भवतु। इतश्च न जायते किञ्चित्। कुतः? तत्र पश्यतु। स्वतो वा परतो वापि न किञ्चित् वस्तु जायते। सदसद् सत् असत् सदसद्वापि न किञ्चित् वस्तु जायते। सम्यक् द्रष्टव्यं। स्वतो वा परतो वापि न किञ्चित् वस्तु जायते। सत् असत् सदसद्वापि न किञ्चित् वस्तु जायते इति विभागः कर्तव्यः तत्र। हम्म। इतश्च न जायते किञ्चित्। यत् जायमानं वस्तु स्वतः परतः उभयतो वा सद्वा असद्वा सदसद्वा न जायते तस्य केनचिदपि प्रकारेण जन्म संभवति। अवगतं खलु? वस्तु स्वतो जायते वा परतः जायते वा उभयतः स्वतः परतः उभयतोपि जायते वा किञ्च जायमानं तत् सद्वा असद्वा सदसद्वा इति विचारेणापि किमपि न सिद्ध्यति। एवञ्च अजातिरेव एवञ्च अजातेरेव परिशेषः इति। भवतु तत्र पश्यतु। हा, तत्र एवम् उपपादयन्ति आचार्याः। पश्यतु। हा, न तावत् स्वयं न तावत् स्वयमेव अपरिष्पन्नात् स्वतः न तावत् स्वयमेव अपरिष्पन्नात् स्वतः स्वरूपात् स्वयमेव जायते यथा घटस्तस्मादेव घटात्। इदानीं जायमानं कार्यं स्वतो स्वतः जायते वा परतः जायते वा इति प्रश्नः खलु। स्वतो जायते इत्यस्य अर्थः कः? इदानीम् उत्पद्यमानमिदं तेनैव स्वस्य स्वमेव कारणं स्वस्मादेव स्वस्य उत्पत्तिः इति स्वतः उत्पत्तिः इति। स्वतः उत्पत्तिः कथं स्यात्? स्वस्य उत्पत्तेः प्राक् स्वस्वरूपस्य असिद्धत्वात् खलु। इदानीम् उत्पत्तेः प्राक् स्वस्वरूपमेव असिद्धम्। असिद्धं चेत् तस्मात् असिद्धात् स्वरूपात् कथं स्वस्य उत्पत्तिः? तदेव पश्यतु। न तावत् स्वयमेव स्वयमेव स्वस्य कारणम् अपरिष्पन्नात् स्वतः अपरिष्पन्नात् स्वतः स्वरूपात् स्वयमेव जायते। यथा घटः तस्मादेव घटात्। घटः स्वस्मादेव नोत्पद्यते खलु। लोके तथा न दृष्टं। भवतु। नापि परतः अन्यस्मात्। परतः नाम अन्यस्मात् जायते। यत् इत्युक्तौ तदपि न सम्भवति। भवतु। यथा घटः पटात् जायमानो दृष्टो वा? घटापेक्षया अन्यः यः पटः पटादिः यः कोऽपि स्वीकरोतु। एवञ्च अन्यस्मात् घटो जायते इति क्वचित् दृष्टं वा? अतः कार्यं स्वतः यथा न जायते तथा परतोऽपि न जायते। यथा घटः यथा घटात् पटः पटात् पटान्तरम् तथा नोभयतः विरोधात्। स्वतः परतश्च उभयतोऽपि जायते इत्यपि वक्तुं न शक्यते विरोधात्। एकस्य उभयतः जातिः किञ्च उभयमपि एकैकं न सम्भवति चेत् मिलित्वापि न सम्भवति खलु। विरोधात्। यथा घटपटाभ्यां घटः पटो वा न जायते किमपि। घटः स्वस्मात् घटात् अन्यस्मात् पटाच्च उभयतः जायते इति अस्ति वा कुत्रापि? नास्ति तथा प्रतीतिः। भवतु। अन्या प्रतीतिः लोके प्रसिद्धा। किमिति? घटः मृदः जायते पटः तन्तुभ्यः जायते इत्यस्ति खलु। किञ्चित् घटः अन्यस्मात् जायते इति लोके प्रसिद्धिर्वर्तते। ननु मृदः घटो जायते पितुश्च पुत्रः पितुः सकाशात् पुत्रः जायते इत्यपि प्रसिद्धं खलु। किञ्च अन्यस्माद् अन्यस्य उत्पत्तौ कः क्लेशः? इत्युक्तौ सत्यं
उपलभ्यते लोके। अस्ति जायते इति प्रत्ययः शब्दश्च मूढानां भवतु। एवं च पण्डितानाम् अत्र विचारः, न तु अज्ञानिनां मूढानां। मूढानां सा प्रतीतिरस्तु, नाम अं, मृ- अ, तन्तुभ्यः पटोत्पत्तिः, मृदः घटोत्पत्तिः, पितुः पुत्रोत्पत्तिः इति लोके अज्ञानिनां सा कथा भवतु, अत्र पण्डितानां नाम ज्ञानिनां विचारः चलति। नाम अत्र सम्भवति वा न वा, लोके प्रतीतिर्भवतु, नाम प्रतीतिरस्ति चेत् तावन्मात्रेण सत्यः इति निर्णेतुं न शक्यते खलु। इदानीं चन्द्रः अल्पपरिमाणः दृश्यते, दृश्यते इत्येतावन्मात्रेण तत् यथावत् ग्रहीतुं न शक्यते। तद्वदेव प्रकृते। हम्म। ननु मृदः अस्ति अस्ति जायते इति प्रत्ययः शब्दश्च मूढानां तावेव शब्दप्रत्ययो विवेकिभिः परीक्ष्येते। किं सत्यमेव किं सत्यमेव तव उत मृषा यावता परीक्ष्यमाणे। इदं भवदुक्तं सत्य यद् दृष्टं तत् सत्यमेव वा मृषा वा इति इति परीक्ष्यमाणे शब्दप्रत्यय विषयं वस्तु घटपुत्रादिलक्षणं शब्दमात्रमेव तत् वाचारम्भणं विकारो नामधेयम् इति श्रुतेः। तत्र एवम् अन्वयः कार्यः। तावेव शब्दप्रत्ययौ विवेकिभिः परीक्ष्येते। किं सत्यमेव तौ शब्दप्रत्ययौ उत मृषा इति यावता परीक्ष्यमाणे शब्दप्रत्ययविषयं वस्तु घटपुत्रादिलक्षणं शब्दमात्रमेव इति अवगम्यते। वाचारम्भणं विकारो नामधेयम् इति श्रुतेः। अवगतं खलु? एवम् अन्वयः कल्पनीयः। हम्म, हम्म। अवगतं खलु? नाम किमपि नास्ति, वाचारम्भणं विकारो नामधेयम् इत्यनेन शब्दः प्रत्ययश्च स्वातिरिक्तविषयकम् इति वक्तुं न शक्यते। नाम इदानीं शब्दस्य अन्यः कश्चन अर्थः घटादिकं वर्तते इति वक्तुं न शक्यते। केवलं वाचैव अस्ति इत्यारभ्यते, तत्र किमपि नास्ति इति खलु छान्दोग्यं वदति। एवञ्च एवं रीत्या परमार्थदृष्ट्या यदि पश्यामः तर्हि घटः मृदः सकाशात् घटो जायते, पुत्रः पितुः सकाशात् जायते इत्यादिकं सर्वमपि वृषाभूतं वाक्यं, वृषाभूतं ज्ञानं, सर्वमपि मिथ्यैव इति पर्यवस्यति। किञ्च तस्य स्वरूपं किं, जायमानस्य स्वरूपं किम् इत्यपि विचार्यते खलु। जायमानस्य स्वरूपं सद्वा असद्वा सदसद्वा तदेव पश्यतु। सच्चेन् न जायते सत्वान् मृत् मृत्पित्रादिवत्। तत्र पश्यतु, नाम सत् नाम विद्यमान, विद्यमानस्यैव उत्पत्तिः शक्यते वा इत्युक्तौ नैव शक्यते। यथा विद्यमाना मृत्तिका, विद्यमानश्च पिता उत्पद्यते वा? नास्ति, पुनः नोत्पद्यते। विद्यमानं पुनः कुतः उत्पद्यते? अतः विद्यमानत्वादेव सत्वादेव सतः उत्पत्तिः न भवति। अवगतं? यथा मृत्तिकादीनां विद्यमानानां पुनः उत्पत्तिर्न भवति, तथा कार्यस्यापि सद्रूपस्य न उत्पत्तिः सत्वादेव इति। यद्यसत् तथापि न जायते असत्वादेव शशविषाणादिवत्। इदं तु ज्ञायते, घटपटादिकं न जायते असत्वात्, शशशृङ्गवत्। असत्वादेव न जायते, असत् कदापि न जायते खलु। अतः न किञ्च अथ सदसत् तथापि न जायते विरुद्धस्य एकस्य असम्भवात्। सदसद्रूपम् इत्युक्तौ तदपि न सम्भवति, सत्त्वम् असत्त्वं च विरुद्धम् एकत्र वक्तुं न शक्यते, असम्भवात्। अतः न किञ्चित् वस्तु जायते इति सिद्धम्। येषां पुनः जनिरेव जायते इति क्रियाकारकफलैक्यं फलैकत्वम् अभ्युपगम्यते क्षणिकत्वं च वस्तुनः ते दूरतः एव न्यायापेताः।
नाम अग्रिमे बौद्धानामपि खण्डनम् आगच्छति अनुपदमेव, अतः तेषामपि अत्र योजयित्वा खण्डनप्रकारः दृश्यते, प्रसिद्धः खण्डनप्रकारः। नाम बौद्धैः किमुच्यते, साङ्ख्याः वा किं वदन्ति, कारणरूपेण विद्यमानं कार्यम् अभिव्यक्तं भवति इत्यादिकं किञ्चित् वदन्ति। बौद्धास्तु विज्ञानमात्रं सत्यं खलु तेषाम्, अतः विज्ञानं क्षणिकविज्ञानधारा, क्षणिकविज्ञानधारातिरेकेण किमपि नास्ति। एवञ्च यदुत्पद्यते इति वक्तव्यं घटादिकं तद्वा भवतु, एवञ्च तदुत्पादकं मृत्तिकादिकं यद्वर्तते तद्वा भवतु, तस्य उत्पत्तिः इति क्रिया वा भवतु, तत्र नाम एतत् सर्वं यत् कल्पयति चित्तं तद्वा भवतु, इदं सर्वं विज्ञानमेव। एवञ्च कार्यं कारणं एवञ्च क्रिया, क्रिया नाम उत्पत्तिरूपा क्रिया, इदं सर्वं क्रियाकारकफलादिकं सर्वमपि एकमेव विज्ञानम्। विज्ञानव्यतिरेकेण इदं सर्वं किमपि नास्ति इति सर्वस्यापि विज्ञानैक्यं वदन्ति व्यवहारकालेऽपि। भवतु सः विषयः अत्र आनीय अत्र एवं खण्ड्यते, येषां पुनः जनिरेव जायते, जनिः नाम क्रिया, क्रियैव जायते इति क्रियाकारकफलैक्यम् अभ्युपगम्यते क्षणिकत्वञ्च वस्तुनः। वस्तुनः क्षणिकत्वम् अङ्गीक्रियते, सर्वेषां क्रियाकारकफलादीनाम् एकत्वञ्च अङ्गीक्रियते। ते दूरतः एव न्यायापेताः निरस्यन्ते। इदानीं सिद्धान्ते, अद्वैतसिद्धान्ते प्राबल्यं किमस्ति इत्युक्तौ श्रुत्यनुसारित्वं वर्तते। श्रुतिं प्रथमतः अनुसृत्य तदुक्त अर्थानुगुण्येन युक्तिरचना क्रियते अस्माभिः खलु। प्रथमतः श्रुतिव्याख्यानं क्रियते। श्रुतिव्याख्यातं यथा दृढं भवेत् इत्युक्तौ यथा उपपन्नं भवेत् तथा तदनुसारेण युक्तिकल्पना अस्माभिः क्रियते। किन्तु अन्यैः किं क्रियते, एतैः नाम साङ्ख्यादिभिः किं क्रियते, प्रथमतः युक्तितः कञ्चन अर्थं स्थापयित्वा तदनुगुण्येन श्रुतीनां योजनं कुर्वन्ति। भवतु बौद्धाः किं कुर्वन्ति, श्रुतिमपि नाङ्गीकुर्वन्ति खलु, एवञ्च केवलं बुद्धिशरणाः युक्तिम् उपयुज्यैव सर्वं रचयन्ति, किन्तु तत्सर्वमपि युक्तिबहिर्भूतं भवति। केवलं युक्तिबलम् आश्रित्य रचितः अयं सिद्धान्तः युक्तिबहिर्भूतः भवति इति अत्र सूचितं। सर्वं अयुक्तमेव दृश्यते इति न जायते। क्षणिकत्वञ्च वस्तुनः ते दूरतः एव न्यायापेताः ते बौद्धाः। इदमित्थम् इत्यवधारण क्षणानन्तर अनवस्थानात् अननुभूतस्य स्मृत्यनुपपत्तेश्च भवतु। इदानीं सर्वेषामपि क्षणिकत्वम्, ओके, क्षणिकानां सर्वेषां पदार्थानां इदमित्थम् इति ग्रहणकाले तदेव न भवति। इदानीं प्रथमक्षणे घटः क्षणिकः उत्पन्नः सः घटः इदमित्थम् इति ग्रहणवेलायां नश्यति। भवतु अवगतं खलु, नाम यावत्पर्यन्तं विषयः सम्यक् अवगम्यते तस्मिन् क्षणे, नाम द्वितीय-तृतीयादिक्षणेषु स्वयमेव न तिष्ठति चेत् कथम् इदमित्थम् इति ग्रहणं स्यात्। अननुभूतस्य स्मृतिरपि न सम्भवति। प्रथमक्षणे उत्पन्नस्य द्वितीयक्षणे ज्ञानं वक्तव्यं, द्वितीयक्षणे ज्ञानं वक्तुं तदेव नश्यति, न भवति स्वरूपतः। किञ्च ज्ञानं कथं स्यात् तस्य, अननुभवात् तस्य स्मृतिरपि न स्यात्।
एवञ्च किञ्च तत्र व्याख्याने एवं प्रतिपादितं घटादिषु क्षणिकत्वं युक्तितः ग्रहीतुं न शक्यते। भवतु प्रत्यक्षेण ग्रहीतुं शक्यते वा इत्युक्तौ यावत्पर्यन्तं क्षणिकत्वं तत्र गृह्यते, नाम अयं घटः अयं च क्षणिकः इति द्वितीयक्षणे नाम प्रथमक्षणे एव उत्पन्नक्षणे एव तस्य प्रत्यक्षम् इति भवतु नाम तदुत्तरक्षणे तस्मिन् क्षणिकत्वादिकं गृह्यते इत्युक्तौ तदपि न सम्भवति, तदा तस्य स्वस्य अवस्थाना सम्भवात्। तदेव पश्यतु, इदमित्थम् अयं घटादिः क्षणिकम् इत्यवधारण क्षणान्तर आ, इत्यवधारण क्षणान्तर अनवस्थानात् अननुभूतस्य स्मृत्यनुपपत्तेश्च। अवगतम्? अत्र अस्मिन् श्लोके सर्वम् अवगतं खलु? अग्रे गच्छामि। आचार्य। हम्म। हेतुर्न जायते नादेः फलं चापि स्वभावतः आदिर्न विद्यते यस्य तस्य हि आदिर्न विद्यते। इदानीं इतः प्रभृति किञ्चिदिव बौद्धानां खण्डनम् आरभ्यते। विज्ञानमात्रखण्डनं वक्तव्यम् अनन्तरं, ततः प्राक् विज्ञानवादिमुखेन बाह्यार्थवादिखण्डनमपि कर्तव्यम्। अवगतं खलु? नाम बौद्धाः चतुर्विधाः इति ज्ञायते खलु? बौद्धाः चतुर्विधाः तत्र ज्ञायते खलु? एके नाम सर्वेपि सर्वं क्षणिकमिति वदन्ति, किन्तु तत्रापि भेदाः सन्ति। सर्वं प्रत्यक्षमिति नाम सर्वं प्रत्यक्षमिति एके वदन्ति, अपरे तु अनुमेयं सर्वमिति वदन्ति। किन्तु पक्षद्वयेपि, नाम सर्वं प्रत्यक्षं सर्वम् अनुमेयम् इति पक्षद्वयेपि इदं समानं वर्तते। किमिति? बाह्यार्थः वर्तते इति, बाह्यं वस्तु अस्ति इति। किन्तु अन्ये विज्ञानवादिनः ते किं वदन्ति? बाह्यार्थः नैव वर्तते, विज्ञानमेव वर्तते, तदेव सत्यम् इति वदन्ति। सम्यक्। इदानीं शून्यवादिनस्तावत् विज्ञानमपि नास्ति, सर्वं शून्यं तत्त्वम् इति वदन्ति। इति तेषां चातुर्विध्यं वर्तते खलु? तत्र सम्यक् पश्यामश्चेत् त्रैविध्यमेव अवगम्यते। बाह्यार्थवादिनः, विज्ञानमात्रवादिनः, शून्यवादिनः इति त्रैविध्यं सङ्गृह्य वक्तुं शक्यते। सम्यक्। तत्र प्रथमतः बाह्यार्थवादनिराकरणम् इतिवत् चिन्तयितुं शक्यते। उक्तस्यैव अर्थस्य पुनः किञ्चित् प्रकारान्तरेण कथनमपि। हेतुर्न जायते नादेः फलं चापि स्वभावतः आदिर्न विद्यते यस्य तस्य ह्यादिर्न विद्यते। किञ्च हेतुफलयोः अनादित्वम् अभ्युपगच्छता त्वया बलात् हेतुफलयोः अजन्मैव अभ्युपगतं स्यात्। कथं? अनादेः आदिविरहात् फलात् हेतुर्न जायते, न हि अनुत्पन्नाद् अनादेः फलात् हेतोः जन्म इष्यते त्वया। तत्र किमुक्तं? हेतुः न जायते अनादेः, अनादेः हेतुः न जायते, तत् पश्यतु। इदानीं पूर्वपक्षिभिः किमुच्यते? बीजाङ्कुरन्यायवत्, बीजाङ्कुरवत् हेतुफलादीनाम् अनादित्वम् अङ्गीक्रियते खलु? यथा बीजाङ्कुरप्रवाहस्य अनादित्वं, तद्वत् अस्यापि अनादित्वम् उच्यते। भवतु। एवञ्च बीजाङ्कुरप्रवाहस्य अनादित्वमिव हेतुफलप्रवाहस्यापि अनादित्वं ह्यः अस्माभिः चिन्तितं खलु? एवम् अनादित्वम् अङ्गीकृत्य जातिः उपपादयितुं न शक्यते इति। तदेव पश्यतु। किञ्च हेतुफलयोः अनादित्वम् अभ्युपगच्छता त्वया बलात् हेतुफलयोः अजन्मैव अभ्युपगतं स्यात्। बलात् तदेव अभ्युपगतं भवति। कथम्? अनादेः आदिरहितात् फलात् हेतुर्न जायते खलु?
अस्माभिः ह्यः चिन्तितं अनुत्पन्नाद् वस्तुनः किञ्चित् वस्तु जायते इति वक्तुं न शक्यते तत्र दृष्टान्ताभावः इति अस्माभिः प्रतिपादितः किञ्च इदं हेतुरपि हेतुः नाम धर्माधर्मादिकमपि अनादिः अनादित्वादेव फलात् देहात् न जायते इत्येव वक्तव्यम् अनादेः आदिरहितात् फलात् हेतुः न जायते न हि अनुत्पन्नात् अनादेः फलात् हेतोः जन्म इष्यते त्वया तथा नाभ्युपगम्यते खलु फलं च आदिरहितात् अनादेः हेतोः अजात स्वभावतः एव निर्निमित्तं जायते इति नाभ्युपगम्यते एवं फलमपि आदिरहितात् अनुत्पन्नात् हेतोः जायते निर्निमित्तं जायते इत्यपि स्वभावतः इति वर्तते खलु स्वभावतः इत्यस्य व्याख्यानं निर्निमित्तम् इति निमित्तान्तराभावेन निर्निमित्तं जायते इति अत्र इदमपि सूचितं भवति इदानीं हेतुः अनादिः अनादेः हेतोः फलोत्पत्तिः इत्युक्तौ अनादिः नाम सर्वदा वर्तते तत्पूर्वं सर्वदा वर्तमानात् तस्मात् हेतोः शरीरस्य सर्वदा उत्पत्तिः कुतो नास्ति तत्र नियामकं किमस्ति इदानीमेव हेतोः फलम् उत्पद्यते इदानीं नोत्पद्यते इति इत्युक्तौ तथा नियामकं किमपि नास्ति निर्निमित्तमेव इदम् उत्पद्यते इति वक्तव्यं तदेव सूचयन्ति स्वभावतः इति निर्निमित्तं तस्य उत्पत्तिः तस्मात् अनादित्वम् अभ्युपगच्छता त्वया हेतुफलयोः अजन्मैव अभ्युपगम्यते यस्मात् आदिः कारणं न विद्यते यस्य लोके तस्य ह्यादिः पूर्वोक्ता जातिः न विद्यते कारणवतः एव आदिः अभ्युपगम्यते न अकारणवतः अत्र पश्यतु श्लोके आदिर्न विद्यते यस्य तस्य ह्यादिर्न विद्यते इति वर्तते तत्र किमिति अर्थरहितं भाति खलु यस्य आदिर्न विद्यते तस्य आदिर्न विद्यते कुतः तद् वक्तव्यम् यस्य यस्य वस्त्रं नास्ति तस्य वस्त्रं नास्ति इति वक्तव्यं वा यः न भुङ्क्ते सः न भुङ्क्ते कुतः तथा यः सः इति प्रयुज्य स एव अर्थः पुनः कुतः वक्तव्यः इदानीम् अत्र तदेव वर्तते खलु यस्य आदिर्न विद्यते तस्य आदिर्न विद्यते इति कुतः वक्तव्यम् इति चेत् अत्र प्रथम आदिपदस्य कारणम् इत्यर्थः द्वितीय आदिपदस्य आदिः जन्म इत्यर्थः अवगतं खलु आदिः प्रथमादिपदस्य कारणम् इत्यर्थः द्वितीयादिपदस्य जन्म इत्यर्थः एवञ्च यस्य वस्तुनः आदिः कारणं नास्ति यस्य आदिर्न विद्यते कारणं नास्ति तस्य आदिः जन्म न विद्यते कारणाभावात् जातिः उत्पत्तिः नास्ति इत्यभिप्रायः तदेव उक्तं कारणवतः एव आदिरभ्युपगम्यते न अकारणवतः यस्य कारणं वर्तते तस्य उत्पत्तिः अकारणवतः उत्पत्तिर्नास्ति हेतुफलयोः कारणं किञ्चित् न दृश्यते अतः तयोः उत्पत्तिर्नास्ति इत्येव अजन्मैव तेषाम् उक्तस्यैव अर्थस्य दृढीकरणचिकीर्षया पुनराक्षिपति भवतु अत्र इतः प्रभृति किमस्ति विज्ञानवादिखण्डनम् इति वद् गच्छति तत्पश्य विज्ञानवादिप्रवेशः अत्र एतावत्पर्यन्तं बाह्यार्थस्य खण्डनं जातं खलु बाह्यार्थं कः खण्डितवान् विज्ञानवादी खण्डितवान् इदानीं तस्य विज्ञानवादिनः स्वमतस्य प्रख्यापनं किञ्चिदिव ईषदिव भवति तदनन्तरं तस्य खण्डनं भवति तस्य खण्डनम् अन्ये ये यथा कुर्वन्ति तथा अस्माभिः अनुमोदः तथा क्रमः भवति
तत्र किमस्ति प्रज्ञप्तेः सनिमित्तत्वम् अन्यथा द्वयनाशतः। आ, संक्लेशस्य उपलब्धेश्च परतन्त्रास्थिता मता। किमस्ति प्रज्ञप्तेः सनिमित्तत्वम् अन्यथा द्वयनाशतः संक्लेशस्य उपलब्धेश्च परतन्त्रास्थिता मता इति भवतु। विज्ञानवादी खण्डनमेव अत्र साक्षात् भवतु। विज्ञानवादी प्रवेशः इति नास्ति, विज्ञानवादी खण्डनमेव अत्र पश्यतु। प्रज्ञानं नाम प्रज्ञप्तिः, ज्ञानम् इत्यर्थः। शब्दादि प्रतीतिः इत्यर्थः, नाम शाब्दबोधादिकं वा भवतु यत्किञ्चित् ज्ञानम् इत्यर्थः। तस्य ज्ञानस्य सनिमित्तत्वम् इति अभ्युपगन्तव्यं। सनिमित्तत्वं ज्ञानस्य वक्तव्यं। ज्ञानस्य सनिमित्तत्वं नाम किम् इत्युक्तौ निमित्तं कारणं विषयः इत्येतत् सनिमित्तत्वं सविषयत्वं। ज्ञानस्य कारणं किं? विषयः वर्तते चेदेव खलु ज्ञानं नाम किञ्चित् भवति। एवञ्च ज्ञानस्य कारणं भवति विषयः, निमित्तं तदेव। तेन निमित्तेन सह वर्तते इति कृत्वा सनिमित्तं, तदेव सविषयकम् इत्युच्यते। एवञ्च ज्ञानं सविषयकम् इति तु अवश्यम् अङ्गीकर्तव्यं खलु। प्रज्ञानं प्रज्ञप्तिः शब्दादिप्रतीतिः, तस्याः सनिमित्तत्वं। निमित्तं कारणं विषयः इत्येतत् सनिमित्तत्वं सविषयत्वं। स्वात्मातिरिक्त विषयता इत्येतत् प्रतिजानीमहे। स्वात्मातिरिक्त विषयता नाम किमस्ति? इदानीं यद् ज्ञानं वर्तते तद् ज्ञानं स्वातिरिक्तं किञ्चित् पदार्थं विषयतया अपेक्षते। ज्ञानं स्वस्मिन् स्वमेव विषयः इति तु वक्तुं न शक्यते। विज्ञानवादिनः तथैव वदन्ति, स्वस्मिन् स्वमेव विषयः इति। तथा नैव भवति। ज्ञानं स्वातिरिक्तं कञ्चन वस्तु, किञ्चित् वस्तु विषयतया अपेक्षते। अवगतम् इति प्रतिजानीमहे। न हि निर्विषया प्रज्ञप्तिः शब्दादिप्रतीतिः स्यात् तस्याः सनिमित्तत्वात् सविषयकत्वात्। अन्यथा निर्विषयत्वे शब्दस्पर्शनीलपीतलोहितादि प्रत्ययवैचित्र्यस्य द्वयस्य नाशः अभावः प्रसज्येत। अन्यथा किं स्यात्? द्वयनाशः प्रसज्येत। यदि ज्ञानस्य सनिमित्तत्वं नाङ्गीक्रियते, सविषयकत्वं, तर्हि द्वयनाशः। द्वयो नाम द्वयं नाम वैचित्र्यं प्रकृते अर्थः। नाम इदं पीतज्ञानम्, इदं कुड्यज्ञानम्, इदं घटज्ञानम्, इदं श्वेतज्ञानम् इति रीत्या वैचित्र्यं यत् दृश्यते तदेव अत्र द्वयम् इत्युच्यते। एवञ्च द्वयस्य वैचित्र्यस्य अभावप्रसङ्गः, नाशः नाम अभावप्रसङ्गः। नाम वैलक्षण्यप्रतीतिः न स्यात्। ज्ञाने यद्वैलक्षण्यम् अनुभूयते तद् न स्यात् इत्यभिप्रायः। एवञ्च ज्ञानस्य सविषयत्वं नाङ्गीक्रियते चेत् द्वयनाशो भवति इति कृत्वा तस्य सनिमित्तत्वम् अङ्गीकर्तव्यम्। तदेव कारिकां पश्यतु। द्वयनाशतः, द्वयनाशप्रसङ्गरूपात् कारणात् प्रज्ञप्तेः सनिमित्तत्वं वक्तव्यम्। अवगतम् इति अन्वयः। किञ्च हेत्वन्तरम् अत्र उच्यते संक्लेशस्य उपलब्धेश्च परतन्त्रास्थिता मता इति। तत् पश्यतु। किमस्ति? अतः परेषां तन्त्रं परतन्त्रं शास्त्रान्तरम् इत्यर्थः। तस्य परतन्त्रस्य परतन्त्राश्रयस्य बाह्यार्थस्य ज्ञानव्यतिरिक्तस्य अस्तिता मता अभिप्रेता।
इदानीं विज्ञानवाद्यपेक्षया परतन्त्रमस्ति बाह्यार्थवादितन्त्रम्। एवञ्च बाह्यार्थवादितन्त्रं यदस्ति तस्य आश्रयभूता का वर्तते? बाह्यार्थः। तस्य आश्रयभूतः परतन्त्रस्य आश्रयभूतः बाह्यार्थः। अ, एवञ्च बाह्यार्थस्य परेषां तन्त्रं परतन्त्रम् इति अन्यशास्त्रम्। तस्य परतन्त्रस्य परतन्त्राश्रयस्य बाह्यार्थस्य ज्ञानव्यतिरिक्तस्य अस्तिता मता अभिप्रेता तेषां परतन्त्राणाम् अभिप्रेतम्। न हि प्रज्ञप्तेः प्रकाशमात्रस्वरूप स्वरूपायाः नीलपीतादि बाह्यालम्बन वैचित्र्यमन्तरेण स्वभावभेदेनैव वैचित्र्यं सम्भवति खलु। ज्ञानस्य प्रकाशमात्रस्वरूपस्य वस्तुभेदं विना भेदः उपपादयितुं न शक्यते खलु। तत्र स्फटिकः दृष्टान्तत्वेन अत्र उक्तः। यथा स्फटिकः एकरूपः प्रकाशस्वरूपः वर्तते, तस्य किञ्चित् वैलक्षण्यं वक्तव्यं चेत् कथं वक्तव्यम् इत्युक्तौ तत्र मन्दारपुष्पं स्थापयित्वा इदानीं रक्तो भाति इति वक्तव्यं। तदनन्तरं वर्णान्तरं स्थापयित्वा इदम् एवं भाति इति तत्र वर्णव्यञ्जक उपाधिभेदेन अत्र भेदप्रतीतेः उपपादनं कर्तव्यं खलु। इदानीं रक्तः पीतः इत्यादि प्रत्ययः एकरूपे स्फटिके कथं स्यात्? उपाधिवशादेव स्यात्। एवं ज्ञानस्यापि प्रकाशमात्रस्वरूपस्य एकस्य वैचित्र्यं कथं स्यात्? विषयवशादेव स्यात्। अतः तस्य सविषयत्वम् अङ्गीकर्तव्यम् इत्यभिप्रायः। स्फटिकस्य इव नीलाद्युपाध्याश्रयैर्विना वैचित्र्यं न घटते इत्यभिप्रायः। इतश्च परतन्त्र आश्रयस्य बाह्यार्थस्य ज्ञानव्यतिरिक्तस्य अस्तिता। एवञ्च हेत्वन्तरमुच्यते परतन्त्र आश्रयभूतस्य बाह्यार्थस्य ज्ञानव्यतिरेकेण अस्तिता अवश्यम् अङ्गीकर्तव्यम्। कुतः इत्युक्तौ संक्लेशनं संक्लेशः दुःखं तस्य उपलब्धेः इति। एवञ्च संक्लेशस्य उपलब्धेश्च बाह्यार्थस्य ज्ञानव्यतिरेकेण अस्तिता अवश्यम् अङ्गीकार्या। तदेव पश्यतु। उपलभ्यते हि अज्ञादिदाहनिमित्तं दुःखं यद् यज्ञदाहादि बाह्यं दाहादिनिमित्तं विज्ञानव्यतिरिक्तं न स्यात् ततः दाहादि दुःखं नोपलभ्येत। अस्ति खलु। इदानीम् अग्निं स्पृष्ट्वा दुःखम् अनुभूयते, कण्टकलग्ने दुःखम् अनुभूयते। एवञ्च संक्लेशस्य उपलब्धिः कदा भविष्यति? बाह्यार्थसत्त्वे खलु। बाह्यार्थसत्त्वे अग्निं स्पृष्ट्वा दाहात् दुःखानुभवः। यदि अग्निरेव नास्ति तर्हि तत्स्पर्शने दुःखानुभवः इति कथं स्यात्? इदानीं मोबैल् स्पृष्ट्वा अस्माकं दुःखानुभवः न भवति। मोबैल् स्पर्शमात्रेण अस्माकं दुःखानुभवो नास्ति, किन्तु अग्निस्पर्शने दुःखानुभवो वर्तते। अयं विशेषः कथम् आगच्छति? बाह्यार्थसत्त्वे आगच्छति। बाह्यार्थस्य अभावे कथं स्यात्? न भवति खलु। तदेव अत्र वदन्ति। दाहान् उपलभ्यते तु। एवञ्च संक्लेशस्तु उपलभ्यते तु। अतः तेन मन्यामहे अस्ति बाह्यार्थः इति। न हि विज्ञानमात्रे संक्लेशः युक्तः अन्यत्र अदर्शनात् इत्यभिप्रायः। सम्यक्। इदमेव उक्तं विज्ञानमात्रं सत्यं यदि तर्हि संक्लेशः न स्यात्। यतः अत्र अस्मिन् प्रदेशे दुःखोपलब्धिर्नास्ति, किन्तु प्रदेशान्तरे दुःखोपलब्धिर्वर्तते। यदि विज्ञानमात्रमेव सर्वं तर्हि अत्र दुःखोपलब्धिः अन्यत्र दुःखोपलब्धिर्नास्ति इति कथं व्यत्यासः स्यात्? नैव भवति खलु। अतः अस्ति बाह्यार्थः विज्ञानव्यतिरेकेण इति अङ्गीकर्तव्यम् इति विज्ञानवादिखण्डनं तत्र कृतं किञ्चित्।
अत्र उच्यते पुनः इदानीं किमस्ति इदानीं पुनः विज्ञानवादी अन्यं खण्डयति सद्यः पश्यतु प्रज्ञप्ते सनिमित्तत्वम् इष्यते युक्तिदर्शनात् निमित्तस्य अनिमित्तत्वम् इष्यते भूतदर्शनात् इति सिद्धान्तः इति स्यात् पश्यतु अत्र उच्यते बाढम् एवं प्रज्ञप्तेः सनिमित्तत्वं द्वयसंक्लेशोपलब्धि युक्तिदर्शनात् इष्यते त्वया स्थिरीभव तावत्त्वं युक्तिदर्शनं युक्तिदर्शनं वस्तुनः तथात्वम् अभ्युपगमे कारणम् इत्यत्र भवतु द्वयसंक्लेशाद्युपलब्धेः युक्तिदर्शनात् त्वया इष्यते बाह्यार्थः अस्ति किन्तु तत्रैव स्थिरीभव किञ्चित् कालम् इतोपि तत्र विचारणीयं किञ्चिदस्ति इति अभिप्रायः अत्र वस्तुनः तथात्वं अभ्युपगम्यमाने युक्तिदर्शनमेव कारणम् अतः युक्तितः तत्र किञ्चित् अवगन्तव्यं भवति ब्रूहि किं ततः इति उच्यते निमित्तस्य प्रज्ञप्त्यालम्बनाभिमतस्य घटादेः अनिमित्तत्वम् अनालम्बनत्वं वैचित्र्यहेतुत्वं वैचित्र्य अहेतुत्वं वैचित्र्य अहेतुत्वम् इष्यते अस्माभिः कथं भूतदर्शनात् परमार्थदर्शनात् इत्येततो किमुच्यते तत्र प्रज्ञप्तेः सनिमित्तत्वम् इत्युक्तं खलु पूर्वश्लोके प्रज्ञप्तेः सनिमित्तत्वम् उक्तं सनिमित्तत्वं कथम् उक्तम् आलम्बनत्वेन उक्तं नाम ज्ञानस्य आलम्बनं ज्ञानस्य वैलक्षण्यापादकं वस्तु आदाय विषयमादाय सनिमित्तत्वं ज्ञानस्य उक्तं किन्तु तदेव न सम्भवति कुतो न सम्भवति भूतदर्शनात् भूतं नाम परमार्थसत् परमार्थवस्तुदर्शनात् इत्यभिप्रायः किं परमार्थवस्तुदर्शनं नाम किं परमार्थवस्तुदर्शनेन ज्ञानालम्बनत्वं विषयाणां कुतो न सिद्ध्यति इति चेत् तत्र उच्यते अहि घटः यथाभूतमृद्रूपदर्शने सति तद्व्यतिरेकेण अस्ति अस्ति खलु वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम् इति एवञ्च घटस्य वास्तवं स्वरूपं मृदेव इति यदा तस्य बुद्धिरुदेति तदा मृद्व्यतिरेकेण घटो नाम नैव उपलभ्यते मृद्व्यतिरेकेण अयं घटः नैव वर्तते मृदेव सर्वम् इति खलु ज्ञानं भवति तदेव पश्यतु न हि घटः यथाभूत मृद्रूपदर्शने सति तद्व्यतिरेकेण न मृद्व्यतिरेकेण अस्ति यथा अश्वान् महिषः अश्वात् पृथक् महिषः यथा वर्तते तथा मृत्तिकात् पृथक्त्वेन घटो नाम वर्तते वा व्यक्तिभेदः तत्र नैव अनुभूयते मृत्तिका व्यतिरेकेण घटः वर्तते इति नैव अनुभूयते मृत्तिकैव घटः इत्येव खलु अस्माकं प्रत्ययः पटो वा तन्तुव्यतिरेकेण ग्रहीतुं न शक्यते तन्तवश्च अंशुव्यतिरेकेण इत्येवम् उत्तरोत्तर भूतदर्शने आशब्दप्रत्यय निरोधात् नैव निमित्तम् उपलभामहे इत्यर्थः एवञ्च एवं प्रवाहं यदि पश्यामः नाम इदानीं घटः स्वकारणव्यतिरेकेण नास्ति स्वोपादानव्यतिरेकेण नास्ति इति यथा अवगतं तथा मृत्तिका अपि स्वोपादानव्यतिरेकेण नास्ति पृथ्वीभूतव्यतिरेकेण नास्ति इति तथा तथा गच्छामः स्वकारणं स्वकारणम् इति अन्विषन्तः यदा गच्छामः तदा शब्दप्रत्ययनिरोधः यावत्पर्यन्तं न भवति तावत्पर्यन्तम् उपादानपरम्परा अपि एवमेव गच्छति नाम शब्दः यावत्पर्यन्तम् अर्थान् वदति पंचभूतानां कारणानि पंचसूक्ष्मभूतानि तन्मात्रपदवाच्यानि इति यावत्पर्यन्तम् अस्ति तावत्पर्यन्तम् उपादानप्रवाहेण इदं
स्वोपादानव्यतिरेकेण असत् इत्येव गच्छन् भवति। अन्ततो गत्वा यत्र शब्दप्रत्यये निरोधः भवति ब्रह्मणि तत्रैव उपादानपरम्परा निरुध्यते। ब्रह्मण्येव समाप्तिर्भवति, तावत्पर्यन्तु नैव समाप्तिः। तत्र तु शब्दप्रत्ययो नास्ति ब्रह्मणि। यथा लोके लौकिकशब्दप्रत्ययः भवति, अयं घटः अयं पटः इति, ब्रह्मणि तु तथा नास्ति। इदानीं यद् ब्रह्म इति अस्माभिः वाक्याद् उच्यते तत् सोपाधिकमेव, न तु निरुपाधिकम्। निरुपाधिकस्य तु शब्दशक्यत्वं नास्ति। शब्देन शक्त्या निरुपाधिकं निर्गुणम् उच्यते इति वक्तुं न शक्यते। एवञ्च शब्दप्रत्ययनिरोधपर्यन्तं यावत् एवम् उपादानपरम्परा पृष्ठे गच्छत्येव। अतः शब्दस्य सालम्बनत्वं वक्तुं नैव शक्यते, तत्र वस्तुनः स्वतः अभावात्। अथवा निमित्तस्य अनिमित्तत्वं नाम निमित्तत्वेन अभिमतस्य घटादेः अनिमित्तत्वम् इष्यते इत्युक्तं खलु। तत्र इष्यमाणे हेतुः कः? भूतदर्शनम् इत्युक्तं, परमार्थदर्शनम् इति। अतः तथा मास्तु, अभूतदर्शनात् इति अकारप्रश्लेषं कृत्वा स्थापयामः। इष्यते भूतदर्शनात्, तत्र पूर्वरूपसन्धिर्भवति खलु। पूर्वरूपात् तत्र अकारप्रश्लेषः तथा आदाय अथवा अभूतदर्शनात् बाह्यार्थस्य अनिमित्तत्वम् इष्यते। रज्ज्वादाविव सर्पादेः इत्यर्थः। भ्रान्तिदर्शनविषयत्वाच्च निमित्तस्य अनिमित्तत्वं भवेत्। एवञ्च सर्वस्यापि रज्जौ सर्पज्ञानवत् भ्रान्तिज्ञानविषयत्वात् स्वतः असत्यत्वात् अनिमित्तत्वम् अनालम्बनत्वं, ज्ञाने अनालम्बनत्वम् इष्यते इति। भ्रान्तिदर्शनविषयत्वाच्च निमित्तस्य अनिमित्तत्वं भवेत्, तद्भावे अभावात्। न हि सुषुप्तसमाहितमुक्तानां भ्रान्तिदर्शनाभावे आत्मव्यतिरिक्तः बाह्यार्थः उपलभ्यते। भवतु रज्जौ सर्पज्ञानं भ्रान्तिमात्रं, यतः भ्रान्त्यभावे तत्र सर्पमात्रस्य दर्शनादिति वक्तुं शक्यते। प्रकृते बाह्यार्थदर्शनं भ्रान्तिमात्रम् इति कथं वक्तुं शक्यते? भ्रान्त्यभावे तस्य अनुपलब्धिः अस्ति वा? बाह्यार्थस्य भ्रान्त्यभावे अनुपलब्धिः क्वचित् प्रसिद्धा वा इत्युक्तौ सत्यं प्रसिद्धं तदेव उच्यते। पश्यतु, न हि सुषुप्तसमाहितमुक्तानां भ्रान्तिदर्शनाभावे आत्मव्यतिरिक्तः बाह्यार्थः उपलभ्यते। नैव अस्ति खलु। सुषुप्त्यवस्थायां वा समाहितः नाम समाधौ वर्तमानस्य वा मुक्तस्य वा बाह्यार्थोपलब्धिर्नास्ति। कुतो नास्ति? एतेषां भ्रान्तिर्नास्ति। भ्रान्त्यभावादेव तत्र द्वैतस्य अनुपलब्धिः। न हि न हि उन्मत्तावगतं वस्तु उन्मत्तैरेव तथा भूतं गम्यते। एतेनैव द्वैदर्शनं संक्लेशोपलब्धिश्च प्रत्युक्ता। न हि उन्मत्तावगतं वस्तु उन्मत्तैरेव तथा भूतं गम्यते। उन्मत्तो नाम भ्रान्तः इति। इदानीं भ्रान्तावगतं वस्तु भ्रान्तैरेव अस्ति इति स्वीक्रियते, न तु भ्रान्तिरहितैः। अतः ये भ्रान्तिरहिताः इति सन्ति तैः किं ज्ञातव्यं? बाह्यार्थो नास्ति इत्येव स्वीकार्यम्। यतः सर्वस्यापि कल्पितत्वात्। एतेन संक्लेशोपलब्धिश्च द्वैदर्शनञ्च प्रत्याख्यातं वर्तते। नाम हेतुद्वयं बाह्यार्थसत्त्वे यदुक्तं तद् निराकृतं वर्तते अनेन, तस्यैव अभावात्। नाम बाह्यार्थक्लेशः नास्ति, द्वैदर्शनं किमपि नास्ति, सर्वमपि मिथ्यैव। मिथ्यात्वात् तन्नाङ्गीक्रियते। दुःखमपि मिथ्या, द्वयदर्शनमपि मिथ्यैव भवतु। यस्मान्नास्ति बाह्यनिमित्तम् अतश्चित्तं, अत्र श्लोकः पठ्यताम्। चित्तं न संस्पृशत्यर्थं
नार्थाभासं तथैव च। अ, अभूतो हि अभूतो हि यतश्चार्थः नार्थाभास नार्थाभासस्ततः नार्थाभासस्ततः पृथक् नार्थाभासस्ततः ततः पृथक् इति भवतु। एवञ्च विज्ञानवादी बौद्धमतानुसारेण खलु इदं सर्वम् उच्यते। नाम इदं सर्वं विज्ञानवादी बौद्धमतानुसारेण परपक्षाणां खण्डनं। हा, तत् अनुमोदरीत्या अस्माभिः स्वीक्रियते इति अवगतं। विज्ञानवादी बौद्धैः यत् परखण्डनं क्रियते तदस्माभिः अनुमोदरूपेण स्वीक्रियते इति चिन्तय। भवतु। तत्र किमस्ति? यस्मात् नास्ति बाह्यनिमित्तम् अतः चित्तं न स्पृशत्यर्थम् बाह्यालम्बनविषयत्वम्। हम्म। इदानीं चित्तं नाम विज्ञानस्यैव कश्चन धर्मः। विज्ञानधारा भवति खलु, विज्ञानधारायाः एव कश्चन धर्मः भवति अथवा तदेव वा भवतु, विज्ञानमेव चित्तं नाम ग्राहकत्वेन तत् चित्तम् इति व्यवह्रियते। न बाह्यार्थग्राहकत्वेन विज्ञानधारा किमित्युच्यते? चित्तम् इत्युच्यते। भवतु, तस्य चित्तस्य बाह्यार्थेन संस्पर्शो नास्ति। कुतः? बाह्यार्थस्यैव अभावात्। तदेव यस्मात् नास्ति बाह्यं निमित्तम् अतः चित्तं न न न स्पृशत्यर्थं बाह्यालम्बन विषयं नैव स्पृशति। तस्य अभावादेव नापि अर्थाभासं चित्वात् स्वप्नचित्तवत्। एवञ्च चित्तं अर्थं न स्पृशति इत्येव नास्ति, अर्थाभासमपि न स्पृशति। अर्थाभासः कल्पितः अर्थः। नाम यथा अस्माभिः मिथ्यावस्तु इत्युच्यते, तादृश मिथ्यावस्तु अपि चित्तेन न संस्पृश्यते। कुतः? स्वप्नचित्वादेव। स्वं नाम चित्वात् स्वप्नचिद्वत्। यथा स्वप्ने तत्र बाह्यार्थप्रकाशः वर्तते, नाम सर्वं सूर्यचन्द्रादिकं पर्वतादिकं सर्वं वर्तते इत्येव भाति स्वप्ने। किन्तु तत्सर्वम् अस्ति वा? नास्ति। नास्ति इति कृत्वा चित्तं तादृशवस्तुजातं न संस्पृशति। भवतु, तदाभासं सृजयति वा इत्युक्तौ तदाभासोऽपि नास्ति। आभासो नाम मिथ्याभूतपदार्थः। तस्य मिथ्याभूतपदार्थता अपि नास्ति। अतः मिथ्याभूतपदार्थमपि चित्तं न संस्पृशति। तत् केवलं ज्ञायते। नाम सिद्धान्ते किमुच्यते? ज्ञानव्यतिरेकेण मिथ्याभूतं वा वस्तु अस्ति इति अस्माभिरुच्यते। किन्तु तैः किमुच्यते? विज्ञानं व्यतिरेकेण मिथ्याभूतमपि नास्ति, वस्तु किमपि नास्ति, विज्ञानमेव बाह्याकारेण दृश्यते इति वदन्ति। विज्ञानमेव बाह्याकारेण दृश्यते इति वदन्ति। भवतु, इदानीम् अस्माकं मध्ये प्रवेशः मास्तु, केवलं बुद्धौ अवगमो भवतु इति केवलम् उक्तं मया। नाम अस्मत्तः वैलक्षण्यं किमस्ति? ते मिथ्याभूतमपि अर्थं नाङ्गीकुर्वन्ति, सिद्धान्ते तथा अङ्गीक्रियते इति। तत्र स्वर्णार्थं यस्मान् नास्ति बाह्यं निमित्तम् अतः चित्तं न स्पृशत्यर्थं बाह्यालम्बन विषयम्। भवतु, नाप्यर्थाभासं चित्वात् स्वप्नचित्तवत्। चित्वादेव अर्थाभासमपि न स्पृशति, स्वप्नचित्तवत्। अभूतो हि जागरितेऽपि स्वप्नार्थ भवतु, अभूतो हि किमस्ति? अभूतो हि जागरितेऽपि स्वप्नार्थवदेव बाह्यः शब्दाद्यर्थः यतः उक्तहेतुत्वाच्च। तत्र एवं वक्तव्यम्, अर्थाभासमपि न स्पृशति इति अस्ति खलु। तत्र किमस्ति? चित्तं न संस्पृशत्यर्थं नार्थाभासं तथैव च। अर्थाभासं वा अथवा अर्थं वा न संस्पृशति इति वर्तते। कुतः न संस्पृशति इत्युक्तौ, यतः बाह्यार्थस्य
जागरितेऽपि अभूतत्वात्। अभूतत्वात् नाम असत्वात्। अभूतो हि जागरितेऽपि स्वप्नवदेव बाह्यार्थः इति यतः अत एव न संस्पृशति उक्तहेतुत्वाच्च। नापि अर्थाभासः चित्तात् पृथक्। चित्तमेव हि घटाद्यर्थवत् अवभासते यथा स्वप्ने। किञ्च इदमपि वक्तव्यं, तेषां चित्तम् इति यद्वर्तते नाम तत्तद्विषये ग्राहकं च, तत्तद्विषये ग्राहकं चित्तमेव बाह्याकारेण स्वयमेव परिणामं सम्पाद्य स्वं स्वयमेव पश्यति। अत एव उक्तं खलु स्वस्य स्वविषयकत्वं नास्ति इति पूर्वम्। एतैः तदेव उच्यते, चित्तमेव बाह्यघटाद्याकारेण परिणतमिव भूत्वा बाह्यमिव स्वमेव आत्मानं पश्यति चित्तम्। अवगतम्। एवञ्च बाह्यार्थः नैव वर्तते, बाह्यार्थः अस्ति इति ज्ञानं कीदृशं स्यात्? चित्तमेव तादृश आकारं स्वीकृत्य तथा दर्शयिष्यति इत्येव वक्तव्यम्। अवगतम्। एवञ्च तदेव उच्यते, नाप्यर्थाभासः चित्तात् पृथक् अस्ति। अर्थाभासो नाम चित्तात् पृथक् पृथक् कोऽपि नास्ति। चित्तमेव हि घटाद्यर्थवत् अवभासते यथा स्वप्ने। यथा स्वप्ने चित्तमेव स्वाप्नप्रपञ्चाकारेण अवभासते तद्वत् इत्यर्थः। अयं विषयः अवगतः खलु? प्रज्ञानवादी विज्ञानमात्रास्तित्ववादिविषयः अवगतश्चेत् अग्रे गच्छामि। ननु भवतु, अग्रे गच्छामि वा? आं महोदय। भवतु। निमित्तं न सदा चित्तं संस्पृशत् संस्पृशति अध्वसु त्रिषु अनिमित्तो विपर्यासः कथं तस्य भविष्यति। इदानीं कश्चन क्लेशः आगतः। इदानीं मध्ये अन्यथाख्यातिवादी आगत्य पृच्छति, किमिति? इदानीं भवद्भिः विपर्यासः इत्युच्यते, नाम बाह्यार्थस्य विपर्यासः। भवतु बाह्यार्थस्य विपर्यासः इति वक्तव्यं चेत् विपर्यासस्य प्रतियोगी समीचीनं ज्ञानमपि स्यात्। इदानीं भ्रमः नाम किम्? अप्रमा इत्युच्यते खलु। अप्रमा अपेक्षते चेत् अप्रमायाः प्रतियोगी प्रमा अपि वक्तव्या। तदपि मास्तु, भ्रमः वक्तव्यश्चेत् क्वचित् सत्यता अपेक्षते। नाम यथा आपणे दृष्टं रजतं सत्यम्, आपणे रजतस्य दर्शनं सत्यं, रज्जौ तद्दर्शनम् असत्यं, भ्रमः। एवञ्च क्वचित् भ्रमः वक्तव्यश्चेत् क्वचित् सत्यता वक्तव्या। तथा सत्येव ज्ञानलक्षणा प्रत्यासक्तिः सम्भवति इति तेषां क्लेशः। अतः विपर्यासः वक्तव्यश्चेत् क्वचित् अविपर्यासोऽपि स्यात् इति बुद्ध्या सः पृच्छति। ननु विपर्यासः, यदि विपर्यासः तर्हि असति घटादौ घटाद्याभासता चित्तस्य। नाम चित्तस्य घटाद्याभासता आभासता कदा स्यात्? असति घटादौ। घटादीनाम् अभावे एव घटाद्याभासता वक्तव्या। नाम किम् आगतं? तथा च सति अविपर्यासः क्वचित् वक्तव्यः च विपर्यासः वक्तव्यश्चेत् अविपर्यासः वक्तव्यः। यतः विपर्यासो नाम असति घटादौ ज्ञानम्। असति घटादौ ज्ञानं विपर्यासः, तर्हि घटे सति सः अविपर्यासः एव भवति खलु, आं वा न वा? इदानीं घटादीनाम् अभावे घटादिज्ञानं मृषा भवतु, घटादीनां सत्वे तज्ज्ञानं तु सत्यमित्येव वक्तव्यम्। च क्वचित् सत्यः क्वचित् अविपर्यासोऽपि वक्तव्यः इति चेत् अत्र उच्यते, किमिति? निमित्तं न सदा चित्तं अध्वसु त्रिषु अनिमित्तो विपर्यासः कथं तस्य भविष्यति।
अत्र उच्यते निमित्तं आ, निमित्तं विषयम् अतीत अनागत वर्तमानासु अध्वसु त्रिष्वपि सदा चित्तं न संस्पृशत्येव हि आ, अत्र अयमभिप्रायः वर्तते क्वचित् सत्यता वक्तव्या चेत् नाम अविपर्यासः क्वचित् वक्तव्यश्चेत् तत्र किं वक्तव्यं बाह्यार्थेन सह चित्तस्य संस्पर्शः भवेत् नाम चित्तसंस्पृष्टं बाह्यार्थं सत्यं वस्तु जनयिष्यति तदा नाम सत्यज्ञानोत्पत्तिर्भवति नाम बाह्यवस्तुना चित्तस्य संस्पर्शे समीचीनं ज्ञानम् उत्पद्यते घटवति घटज्ञानम् इति सम्भवति अविपर्यासम् किन्तु तादृशः एव अवकाशः नास्ति यतः कदापि कदाचिदपि बाह्यार्थं विषयं चित्तं न संस्पृशति नैव संस्पृशति बाह्यार्थं कुतः तत्र पश्यन् यदि हि क्वचित् यदि हि क्वचित् संस्पर्शे यदि हि क्वचित् संस्पृशेत् सः अविपर्यासः परमार्थतः इति स्यात् क्वचित् चित्तं विषयं संस्पृशति चेत् तदा अविपर्यासः भवेत् परमार्थः इति भवेत् अतः तदपेक्षया असति घटे घटाद्यवभासता विपर्यासः स्यात् न तु तदस्ति कदाचिदपि चित्तस्य अर्थसंस्पर्शनम् अवगतं खलु नाम चित्तस्य संस्पर्शः घटेन सह वर्तते चेत् तत्र समीचीनं ज्ञानम् उत्पद्यते इति वक्तुं शक्यते तदा तदपेक्ष्य इदं समीचीनज्ञानम् इदम् असमीचीनज्ञानम् इति तदपेक्ष्य वक्तुं विभागः कर्तुं शक्यते किन्तु स एव अवकाशः अत्र नास्ति कदापि काले नाम भूते वा वर्तमाने वा भविष्यद्वा कदापि चित्तं वस्तु न संस्पृशति वस्तु संस्पर्शं विनैव चित्तं विषयावभासं जनयिष्यति सम्यक् तदेव उच्यते तदस्ति कदाचिदपि चित्तस्य अर्थसंस्पर्शनं तस्मात् अनिमित्तः विपर्यासः कथं तस्य चित्तस्य भविष्यति न कथञ्चित् विपर्यासः अस्ति इत्यभिप्रायः चित्तस्य विपर्यासो नाम अर्थसंस्पर्शनं चित्तस्य असङ्गस्वभावः असङ्गस्वभावस्य चित्तस्य विपर्यासो नाम संगत्वम् अर्थसंस्पर्शः अर्थसंस्पर्शः विपर्यासः चित्तस्य कथं स्यात् न कथञ्चित् भविष्यति असङ्गत्वादेव एवञ्च अन्ततो गत्वा किमागतम् अयमेव हि स्वभावश्चित्तस्य यदुत असति निमित्ते घटादौ तदवभासनम् एवञ्च चित्तस्य ज्ञानस्य असङ्गस्वभावता वर्तते बाह्यार्थोऽपि नास्ति उभयमपि बाह्यार्थः स्वतः नास्ति चित्तं स्वतः असङ्गम् असङ्गत्वात् बाह्यार्थस्य अभावादपि चित्तं कदाचिदपि बाह्यार्थं न स्पृशति इति कृत्वा कदाचिदपि ज्ञानम् अविपर्यस्तं न स्यात् नाम अविपर्यस्तं ज्ञानम् इत्येव नास्ति सर्वदापि ज्ञानं विपर्यस्तमेव तदेव अत्र उच्यते ज्ञानस्य तादृशी शक्तिर्वर्तते कीदृशी शक्तिः अविद्यमानेऽपि घटादौ घटाद्यवभासं जनयिष्यति चित्तं घटः नास्ति चेदपि घटः अस्ति इति प्रतीतिं जनयिष्यति घटः नास्ति सर्वोऽपि प्रपञ्चः एवमेव सर्वोऽपि प्रपञ्चः नैव वर्तते किन्तु अस्ति इति दर्शयति चित्तम् इति तेषां बौद्धानां विज्ञानास्तित्ववादिनां भवतु अग्रे गच्छामः तत्र किमस्ति तस्मान् न जायते चित्तं चित्तदृश्यं न जायते तस्य पश्यन्ति ये जातिं खे वै पश्यन्ति ते पदम् भवतु एतावत्पर्यन्तं विज्ञानवादिभिः इतरखण्डनं जातम् इदानीं तामेव युक्तिमादाय विज्ञानवादिखण्डनम् इदानीं सद्यः प्रचलति पश्यतु प्रज्ञप्तेः सनिमित्तत्वं इत्येतद् प्रज्ञप्तेः सनिमित्तत्वं इत्यादि एतदन्तं विज्ञानवादिनः बौद्धस्य वचनम्
ततः प्रभृति एतावत्पर्यन्तं विज्ञानवादिनः बौद्धस्य वचनं बाह्यार्थ बाह्यार्थवादी पक्षप्रतिषेध परम् आचार्येण अनुमोदितम्। तेन विज्ञानवादिना बाह्यार्थवादी निराकृतः। सः निराकरणवादः आचार्यैः अनुमोदितः। एतावत्पर्यन्तम् तदेव हेतुं कृत्वा तत् तत्पक्षप्रतिषेधाय तदिदमुच्यते तस्मादित्यादि। नाम विज्ञानवादिना यः निराकरणप्रकारः आदृतः तमेव निराकरणप्रकारम् आदाय तस्यैव विज्ञानवादिपक्षस्यैव इदानीं निराकरणं क्रियते। पश्यतु, तस्मान् न जायते चित्तं चित्तदृश्यं न जायते। यस्माद् असत्येव घटादौ घटाद्याभासता चित्तस्य विज्ञानवादिना अभ्युपगता तदनुमोदितम् अस्माभिः इति भूतदर्शनात् तत्सर्वम् अनुमोदितं। वस्तु वस्त्वभावात् वस्तु संस्पर्शो नास्ति इत्यादिकं सर्वं यत् पूर्वम् उक्तं तत् सर्वम् अनुमोदितम्। तस्मात् तस्यापि चित्तस्य जायमानावभासता असत्येव जन्मनि युक्ता भवितुम् अर्हति इत्यतः न जायते चित्तम्। भवतु, चित्तं नाम ग्राहकः कश्चन पदार्थः उक्तः खलु, अन्तः मनः वा यत्किञ्चित् भवतु, तच्चित्तमपि न जायते इत्येव स्वीकुर्मः। यथा घटादीनां बाह्यार्थानां घटादीनां जन्म अभावेपि तस्य अवभासः स्वीकृतः। नाम घटादीनां स्वतः अभावेपि तस्य अवभासः स्वीकृतः खलु। एवमेव चित्तस्य अभावेपि, नाम चित्तस्य मिथ्यात्वेपि, मिथ्यात्वम् इत्यपि नास्ति, चित्तस्य अभावेपि जन्मैव नास्ति चित्तस्य अभावेपि तत्प्रकाशः कुतो न स्यात्। चित्तस्यापि अजातिर्भवतु, तदेव पश्यतु। तस्मात् न जायते चित्तं, चित्तमपि तस्मात् न जायते, तस्मादेव कारणात्। यथा बाह्यार्थो न जायते तथा चित्तमपि न जायते। चित्तदृश्यं न जायते, यथा चित्तदृश्यं न जायते तथा चित्तमपि न जायते इत्यभिप्रायः। आचार्य, पश्यतु, वदतु। चित्तं न जायते इति चित्तं न जायते, परन्तु तन्मनः सृजते इति श्रुत्या तु मनसः वक्तुं शक्यते। नाम तथा किम्, इदानीं मनः इत्येव नास्ति, आत्मनः आकाशः सम्भूतः, आकाशाद् वायुः, वायोरग्निः इति सर्वेषां पदार्थानां श्रुत्या उत्पत्तिराम्नायते। आम्नानं नास्ति इति नोच्यते। किन्तु अत्र सिद्धान्ते द्वैविध्यमस्ति। किमिति? व्यवहाराङ्गीकारः, व्यवहार अनङ्गीकारः इति। व्यवहार अनङ्गीकारपक्षे तत्र आत्मन आकाशः, आकाशाद् वायुः इत्यादीनां किं कर्तव्यम् इत्युक्तौ स्वार्थे तात्पर्यं नास्ति। यथा अर्थवादस्य विधेये एव तात्पर्यं, विधेयस्तवनमेव करोति, स्वार्थे तात्पर्यं नास्ति इति मीमांसकाः वदन्ति। तद्वदेव तत् साम्यमेव उच्यते। तद्वदेव अत्र किमस्ति, आत्मनः आकाशसम्भूतः तन्मनोसृजतः इति सर्वं स्वीकरोतु, तत्सर्वम् अर्थवादमात्रं। कं प्रति अर्थवादत्वम् इत्युक्तौ आत्मस्वरूपनिरूपणं प्रति अर्थवादः। नाम सर्वेषामपि वेदान्तवाक्यानाम् अद्वितीये ब्रह्मण्येव तात्पर्यं, स्वार्थे तात्पर्यं नैव वर्तते इति अस्मिन् पक्षे वक्तव्यं। नाम दृष्टिसृष्टिवादवत् अयं दृष्टिसृष्टिवादः इत्येव, इतोपि दृष्टिसृष्टिरिति इत्यपि नास्ति। कश्चन एकः पक्षः विष्णुपुराणप्रसिद्धः वर्तते, दृष्टिरेव सृष्टिः, नाम दृष्टिव्यतिरेकेण सृष्टिर्नास्ति। भवतु, साधनार्थं तदुपयुज्यते चेत् तथा वक्तुं क्लेशः कोऽपि नास्ति। शुद्धं चैतन्यम् एकमेव वर्तते, तदतिरिक्तं किमपि नास्ति इत्यङ्गीकारे अस्माकम् अनुकूलमेव, तत्र प्रतिकूलता कापि नास्ति। भवतु, व्यवहार अङ्गीकारपक्षे तु परिभाषादिप्रभृति, नाम इदानीं अस्मादृशाः इदानीं तत्र मध्यमाधिकारिणोऽपि न, अधमाधिकारिणः अस्मादृशाः
इदानीम् अस्मादृशानाम् अधमाधिकारिणाम् इदानीमेव प्रवेशः अस्माकं वर्तते खलु। अस्मादृशानां ज्ञानार्थं सृष्ट्याद्युपन्यासः सर्वमस्ति मनः वर्तते इदं सर्वमस्ति किन्तु तद् मिथ्याभूतम् इति उच्यते। अवगतम्? एवञ्च तत्र उत्तमाधिकारिणः ये सन्ति तान् कारिणः बुद्धौ संस्थाप्य अयं विचारः अयम् उपदेशः चलति। माण्डूक्यं तथैव भवति। अवगतं खलु? तेषां मते मनोसृजता इत्यादिकं किमपि नास्ति। सर्वोऽपि वेदः अद्वितीयमेव ब्रह्म बोधयति। मध्ये अवान्तरतात्पर्यादिकं किमपि न भवति। भवतु अवगतो वा विषयः? किं भो? आचार्य अवगतं खलु? तत्र आमाम् इतोपि सन्देहः वर्तते चेत् प्रष्टुं शक्यते। अवगतं खलु भवतु? भवतु एतावत्पर्यन्तं किमस्ति चित्तं न जायते इति वदन्ति खलु। नाम विज्ञानवादिनः यस्मात् कारणात् बाह्यार्थस्य असत्वं वदन्ति तस्मादेव कारणात् चित्तस्यापि अभावो भवतु इत्यभिप्रायः। यथा चित्तदृश्यं न जायते अतः तस्य चित्तस्य अदे न यथा चित्तदृश्यं न जायते तथा चित्तमपि न जायते। भवतु एतावत्पर्यन्तं जातं। तस्य पश्यन्ति ये जातिं खेवै पश्यन्ति ते पदम् इत्यस्य व्याख्यानम्। अतः मम चित्तं नोत्पद्यते इति कृत्वा अतः तस्य चित्तस्य ये जातिं पश्यन्ति विज्ञानवादिनः क्षणिकत्व दुःखित्व शून्यत्व अनात्मत्वादि च नाम इत्यादिकं सर्वं पश्यन्ति। क्षणिकत्वं दुःखित्वं शून्यत्वम् अनात्मत्वम् इत्यादिकं सर्वं यत् पश्यन्ति तेनैव चित्तेन चित्तस्वरूपं द्रष्टुम् अशक्यं पश्यन्तः खेवै पश्यन्ति ते पदं पक्ष्यादीनाम्। भवतु। इदानीं दूरतः आकाशे पक्षिः गम्यते। गमनवेलायां तस्य पादः ग्रहीतुं शक्यते वा द्रष्टुं शक्यते वा? न दृश्यते खलु। तत्र पक्षेः आकारविशेषः ज्ञातुं शक्यते दूरतः पतनवेलायां, किन्तु तस्य पादविशेषः ज्ञातुं न शक्यते। अशक्यं पादविशेषं ज्ञातुं ये प्रयतन्ते तद्वत् अशक्यं चित्तस्य अस्तित्वं दुःखित्वं शून्यत्वं इत्यादिकं सर्वमपि एते द्रष्टुं यतन्ते किन्तु तत् नैव ग्रहीतुं शक्यते, नाम साधयितुं नैव शक्यते। अतः इतरेभ्योऽपि द्वैतवादिभ्यः अत्यन्तसाहसिकाः इत्यर्थः। इतरद्वैतवाद्यपेक्षया एते अत्यन्तं साहसिकाः। अतः विज्ञानव्यतिरिक्तं किमपि नास्ति इति वदन्तः एव विज्ञानव्यतिरिक्तं सर्वं पश्यन्ति, साधयितुम् इच्छन्ति, चित्तमपि तादृशं स्वीकर्तुम् इच्छन्ति। भवतु। येऽपि शून्यवादिनः पश्यन्तः एव सर्वशून्यतां स्वदर्शनस्यापि शून्यतां प्रतिजानते ते ततोपि साहसिकः तराः खं मुष्टिनापि जिघृक्षन्ति। भवतु। विज्ञानवादिभिः विज्ञानव्यतिरिक्तं किमपि नास्ति इत्युक्त्वा सर्वं पश्यन्ति, नाम दृश्यमानं सर्वं विज्ञानव्यतिरिक्तं नास्ति इति कृत्वा कथञ्चित् क्षणिकत्वादिकं कल्पयन्ति। भवतु नाम ये शून्यवादिनः ते तु किं कुर्वन्ति? सर्वमपि गृह्णन्ति। नाम तत्र ग्राह्यं वस्तु तस्य ग्रहणं ग्रहीता तृतीयमपि नास्ति सर्वं शून्यमिति वदन्ति। यः निराकर्ता सोऽपि नास्ति इति ते वदन्ति। इदानीम् इदं मास्तु इति वक्तुं कश्चन अपेक्षते खलु। सोऽपि निराकर्ता अपि नास्ति इति वदन्ति। दृश्यं नास्ति, दर्शनं नास्ति, द्रष्टा अपि नास्ति, किमपि नास्ति, सर्वं शून्यम् इति वदन्ति। एवञ्च एते अत्यन्तं साहसिकाः, इतोपि साहसिकाः इति अत्र उच्यते। भवतु। भवतु अत्र स्थापयामः।
इतः प्रभृति श्वः पश्यामः। इदमेव किञ्चित् अग्रे गच्छति, अत्र स्थापयामि। अस्तु प्रणामः। वा।